ఓం శ్రీ దత్తాయ నమ ఈ స్తోత్రాన్ని పఠించడం వల్ల మీకు సర్వ అరిష్టములు తొలగును గ్రహ బాధలు ఈతి బాధలు రుణ బాధలు శత్రు బాధలు రోగ బాధలు వంటివి దరిచేరవు కష్టం అనేది రాదు మీరు ఏ కార్యం తలపెట్టినా విజయం వరిస్తుంది భక్తితో శ్రద్ధతో ఈ స్తోత్రాన్ని పఠించండి దత్తాత్రేయ అనుగ్రహం పొందండి भूतप्रीतपिशाचाद्या यस्य स्मरणमात्रतः दत्तात्रेयं मामितम् यन्नामस्मरणाद्दैन्या पापं तावञ्च नश्यति भीतिग्रहर्ति दुःस्वप्नम् दत्तात्रेयं नमामितं ददृस्फोटककुष्ठादि महामारीविघाचिका नश्यन्त्यनेऽपि रोगाश्च दत्तात्रेयं नमामितं सङ्गजादेशकालो दपी साङ्क्रमिकागदः शाम्यन्ति यस्मरणतो दत्तात्रीयं नमामितं सर्सवृश्चिकदष्टानां विषातानां शरीरिणां यन्नामासान्तिदं शीघ्रं नमामि तं त्रिविदोत्तात्पतशमनं त्रिविधारिष्टनाशनम् यन्नामक्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादिप्रयोगह्यस्य केतनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यच्चिष्यस्मरणात्सद्यो गतनष्टादि लभ्यते या ईश सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभ यशः कामा धातु दत्तस्य यस्तवं भोगमोक्षप्रदास्येधं पठे प्रियो भवेत् इति श्री दत्तात्रेयसर्वारिष्टनिवारणस्तोत्रम् సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి